Lakshmi Ashtottara Shatanama Stotram. This hymn is the lyrical recitation of 108 names composed for the worship of goddess Lakshmi. It is believed that goddess Parvati once asked Lord Shiva to let her know the greatness of goddess Lakshmi and the names that can be recited to appease her so that people can get her blessings. Lord Shiva thereupon gave to goddess Parvati these names of goddess Lakshmi. In this hymn, first there is a prelude containing the conversation between Devi and Shiva. Then there is a salutations to goddess Lakshmi followed by 108 names. The hymn concludes with a Palashruti, namely the benefits of reciting this hymn. Om Devyuvache Devadeva Mahadeva Trikalajñamaheshwara Karunakara Devesha Bhaktanugrahakaraka Ashtottara Satam Lakshmyaha Shrotum Ichchami Tattvataha Ishvara Uvacha Devi Sadhu Mahabhage Mahabhagya Pradayakam Sarva Ishwaryakaram Punyam Sarva Papa Pranashanam Sarva Daridya Shamanam Shravanat Bhakti Muktidam Rajavashyekaram Divyam Guhyat Guhyataram Param Durlabham Sarvadevanam Chatussashti Kalaspadam Padmadinam Varantanam Vidhinam Nityadajakam Samastadeva Samsevyam Animadyashtasiddhitam Kimatra Bahunokhtena Devi Pratyakshadajakam Tava Prityadhyavakshami Samahitamana Shunu Ashtottara Satasyasya Mahalakshmi Stu Devata Klim Bijapadamithyuktam Shaktistu Bhuvaneshwari Anganyasa Karanyasa Sayityadi Prakirtitaha Dhyanam Pande Padmakaram Prasannapadanam Saubhagyatam Bhagyadam Hastabhyam Abhayapradam Maniganaihi Nanavidhair Bhushitam Bhaktabhishtabalapradam Haihara Brahmadhivisevitam Parshve Pankadasankapadmanidvihi Yuktam Sada Shaktibihi Sarasijanayane Sarojahaste Dhavalataram Shugakandhamalya Shobhe Bhagavati Harivallabhe Manojne Tribhuvana Bhuti Kari Prasida Mahyam Om Prakritim Vikritim Vidyam Sarva Bhuta Hita Pradam Shraddham Vibhutim Surabhim
नमामि परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम् अदितिं चदितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवाम् अनुग्रहपरां बुद्धिम् अनघां हरिवल्लभाम् अशोकाम् अमृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरां इन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धराम् उदाराङ्गां हरिणीं हेममालिनीं धनधान्यकदीं सिद्धिं श्रैणसौम्यां शुभप्रदां नृपवेश्म गदानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरा श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरा त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत् कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये त्रिकालं यो जपेत् विद्वान् षण्मासं विजितेन्द्रियः दारिद्र्यदंसनं कृत्वा सर्वमाप्नोत्ययत्नतः देवी नाम सहस्रेषु
पुण्यमष्टोत्तरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः भृगुवारे शतं धीमान् पठेद् वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इव भूतले दारिद्र्यमोचनं नाम स्तोत्रमम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः भुक्त्वा तु विपुलान् भोगान् अस्याः सायुज्यमाप्नुयात् प्रातःकाले पठेन्नित्यं सर्वदुःखोपशान्तये पठंस्तु चिन्तयेद्देवीं सर्वाभरणभूषिताम्।